अथ दिव्यकवचम्। अस्य श्री चण्डीकवचस्य ब्रह्मा ऋषि अनुष्टुप् चामुण्डा देवता अगन्यासोक्तमात्रो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बाप्रीत्यर्थे सप्तति पाठाङ्गत्वेन पाठे विनियोगः। ॐ नमः चण्डिकायै। ॐ मार्कण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरणं नृणां यन्न कश्चिदाख्यातं तन्मे ब्रूहि पितामह। ब्रह्मोवाच। अस्ति गुह्यतं मम विप्र सर्वभूतोपकारकं दिव्यास्तु कवचं पुण्यं तत्क्षणस्व महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तिता। उक्तान्यतानि नामानि ब्रह्मणैव महात्मना अग्न्या दह्यमानस्तु शत्रुमध्ये गतो रणे विस्मे दुर्गमे चैव भयार्तः शरणं गता। नातेषां जायते किञ्चिद् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि। एस्तु भक्त्या स्मृता नूनं तेषां बुद्धिप्रजायते ये त्वां स्मरन्ति देवीसि रक्षसे तान्न संशया। प्रेतसंसादु चामुण्डा वाराही महिषासना ऐन्द्रियगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वशारूढा कौमारी शिखवाहिना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता। इत्येता मातरा सर्वा सर्वयोगसमन्विता नानाभरणशोभाढ्या नानारत्नपशोभिता दृश्यन्ते रथमारूढा दिव्या क्रोधशमाकुला शङ्खं चक्रं गदां शक्तिं हलं चामुष्लायुधं खेटकं तोमरं चैव परशुं पाशमेभिः च कुन्तायुधं त्रिशूलं च सारङ्गमायुधमुत्तमम् दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्तायुधानीत्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साये महाभयविनाशिनी। त्राहि मां देवी दुष्प्रक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्षतु मामेन्द्री आग्नेयामग्निदेवतां रक्षणे वतु वाराही नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद् वायव्यां मृगवाहिनी उदीच्यां पातु कौमारी ईशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् हस्ताद्वैष्णवी तथा। एवं दश दिशो रक्षेत् चामुण्डा शववाहना जया मे चाग्रता पातु विजया पातु पृष्ठता अजिता वामपार्श्वे तु दक्षिणे च पराजिता। शिखां मध्योतनी रक्षेत् दुमामूर्ध्नि व्यवस्थिता मालाधरी ललाटे च भ्रुवौ रक्षेत् यशस्विनी नेत्रां च भ्रुवोर्मध्ये यं घण्टा च नासिके शङ्खिनी चक्षुषोर्मध्ये श्रोत्रद्वयोर्वासिनी कपोलौ कालिका रक्षेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टां च महामाया च तालुके कामाक्षी च मुखं रक्षेत् वाचा मे सर्वमङ्गला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा बहिर्कण्ठे नलिकां नलकूबरी स्कन्धयोर्खड्गने रक्षेत् बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् दम्बिका चाङ्गुलीषु च
नखान् शूलेश्वरी रक्षेत् कुक्षौ रक्षेत् कुलेश्वरी स्त्रौ रक्षेन् महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्रं गुदे महेशवाहिनी कट्यां भगवती रक्षेत् जानुनी विन्ध्यवासिनी जंघे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुलीषु श्रीरक्षेत् पादाधस्थलवासिनी नखान्दष्टकारी च केशांच ऊर्ध्वकेशनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसान्नासान् न्यष्टिमेधांसि पार्वती अन्त्राणिकारात्तिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूड़ामणिस्तथा ज्वालामुखी नखोज्ज्वाला मविद्यां सर्वसिन्धुषु शुक्रं ब्रह्माणि मे रक्षेत् छायां छत्रेश्वरी तथा अहङ्कारं मनोबुद्धि रक्ष मे धर्मधारिणीं प्राणपानौ तथा व्यानं मुदानं च शमानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दस्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्षेन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशा कीर्ति च लक्ष्मी धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मी भार्यां रक्षतु भैरवी पंथानां सुखता रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वथा स्थिता रक्षाहीनं तु यतस्थानं वर्जितं कवचेन तु तस्रं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदीक्षेषु भुवात्मनां कवचेनोऽमृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभस्य विजया सर्वकामिका यं यं चिन्तते कामं तं तं प्राप्नोति निश्चितं परमेश्वरमतलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः सङ्ग्रामेष्वपराजिता त्रैलोक्ये तु भवेत् पूज्या कवचेनोऽमृतोत्तमान् इदं तु देव्या कवचं देवानामपि दुर्लभं या पठेत् प्रयतो नित्यं तिसन्ध्यं शुद्ध्यान्वितां देवी कला भवेत् तस्य त्रैलोक्येष्वपराजिता जीवेत् वर्षशतं साग्र मम मृत्युविवर्जिता नश्यन्ति व्याधा सर्वे लूटा विस्फोटकादया स्थावरं जङ्गं चैव कृत्यं चापि यद्दिशम् अविचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचरा खेचराश्चैव जलजाश्चोत्पदेशिका सहजा कुलजा माला डाकिनी शाकिनी तथा अन्तरिक्षचरा घोरा डाकिन्याश्च महाबला गर्भूतपिशाचाश्च यक्षगन्धर्वराक्षसा ब्रह्मराक्षसवेताला कूष्माण्डा भैरवादया नश्यन्ति दर्शनात् तस्य कवचे हृदि संस्थिते मनोन्नति भवेद्राज्ञस् तेजो वृद्धिं करं परं यशसा वर्धते सोऽपि कीर्तिमण्डलभूतले जपे सप्तति चण्डी कृत्वा तु कवचं पुरा यावत् भूमण्डलं धत्ते सशैलवनकाननं तावत् तिष्ठति मेदिन्यां सन्तति पुत्रपौत्रिकी देहन्ते परमं स्थानं यत् सुरैरपि दुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादता लभते परमं रूपं शिवेन सह मोदते इति दिव्या कवचं सम्पूर्णं श्रीजगदम्बार्पणमस्तु। ओम अस्य श्री अर्गला स्तोत्र मंत्रस्य विष्णुऋषिः अनुष्टुप्छन्दः महालक्ष्मीर्देवता जगदम्बा प्रीत्यर्थे सप्तति पाठाङ्गत्वेन पाठे विनियोगः। ओम नमः चण्डिकायै। मार्कण्डेयवाच
ॐ जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोस्तुते। जय तुम देवी चामुण्डे जय भूतार्तिहारिणे जय सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैटभविद्रावी विधात्री वरदे नमः। रूपं देहि जयं देहि यशो देहि दृशो जहि महिषासुरनिर्नाशी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दृशो जहि रक्तबीजवधे देवी चण्डमुण्ड विनाशिनी। रूपं देहि जयं देहि यशो देहि दृशो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य च मर्दिनी। रूपं देहि जयं देहि यशो देहि दृशो जहि वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि दृशो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि दृशो जहि न तेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि दृशो जहि स्तुवद्भ्यो भक्तिपूर्वं त्वां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि दृशो जहि चण्डिके सततं ये त्वमर्चन्ति ते भक्तिता। रूपं देहि जयं देहि यशो देहि दृशो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं। रूपं देहि जयं देहि यशो देहि दृशो जहि विदेहि दुषितां नाशं विदेहि बलमुच्चिकै। रूपं देहि जयं देहि यशो देहि दृशो जहि विदेहि देवि कल्याणं विदेहि परमां श्रियं। रूपं देहि जयं देहि यशो देहि दृशो जहि सुरासुर शिरोरत्न निगृष्ट चरणेऽम्बिके। रूपं देहि जयं देहि यशो देहि दृशो जहि विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि दृशो जहि प्रचण्ड दैत्यदर्पघ्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि दृशो जहि चतुर्भुजे चतुर्वक्त्रे संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दृशो जहि कृष्णेन संस्तुते देवी सत्सद्भक्त्या सुराम्बिके। रूपं देहि जयं देहि यशो देहि दृशो जहि हिमाचलसुतानाथो संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दृशो जहि इन्द्राणीपतिसद्भावो पूजिते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दृशो जहि देवी प्रचण्डदौर्दण्ड दैत्यदर्पविनाशिनी। रूपं देहि जयं देहि यशो देहि दृशो जहि देवी भक्तजनोद्धाम दत्तानन्दोदयम्बिके। रूपं देहि जयं देहि यशो देहि दृशो जहि पत्नी मनोरमां देवी मनोवृत्तानुसारिणीं तारिणी दुर्गसंसारस्य सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरा स तु सप्तसप्तिसङ्ख्या परमाप्नोति सम्पदाम्। इति देव्या कवचम् अर्गलास्तोत्रं सम्पूर्णं श्रीजगदाम्बार्पणमस्तु। ॐ अस्य श्री कीलकमन्त्रस्य शिवऋषि अनुष्टुप्छन्दा महासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थं सप्तति पाठाङ्गत्वेन पाठे विनियोगः। ॐ नमश्चण्डिकायै मार्कण्डेय उवाच ॐ विशुद्धिज्ञानदेयाय त्रिवेदी दिव्यचक्षुषे श्रेयाप्राप्तिनिमित्ताय नमः सौमार्धारिणे सर्वमेतद्विजानीयां मन्त्राणामभिकीलकं सोऽपि क्षेममवाप्नोति सततं याप्य तत्परां सिद्ध्यन्त्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तुवतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधं तत्र न किञ्चिदपि विद्यते विना याप्येन सिद्ध्येतो सर्वमुच्चाटनादिकं
समग्रण्यपि सिद्ध्यन्ति लोकशङ्कामिमां हर कृत्वा निमन्त्रयामासो सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तच्च गुप्तं चकार सः समाप्तिर्न च पुण्यस्य तां यथावन्नियन्त्रणां सोऽपि क्षेममवाप्नोति सर्वमेव न संशया कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितां ददाति प्रतिगृह्णाति नान्यथैषा प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायैनां नित्यं जपति संस्कृतं सा सिद्धा सा गणासोऽपि गन्धर्वो जायते नरा न चैवाप्यतस्तस्य भयं क्वापि हि जायते नापि मृत्युवशं याति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारब्ध कुर्वीतो न कुर्वाणो विनश्यति ततो ज्ञात्यैव सम्पन्नो विधं प्रारभ्यते बुधै सौभाग्यादिचा यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यमिदं शुभं शनैस्तु जाप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चिकै भवत्येव समग्रापि तथा प्रारभ्यमेव तत् ऐश्वर्यं यत् प्रसादेन सौभाग्यमारोग्यसम्पदा शत्रुहानि परो मोक्षा स्तूयते सा न किं जनै इति दिव्या कीलकस्तोत्रं सम्पूर्णं श्रीजगदम्बार्पणमस्तु।